श्रीमद् वाल्मीकि रामायणम सुंदरकांडम अष्टात्रिमशः सर्गः तत सकपि शार्दूलस्थेन वाकेन तोषितः सीता मुवाचत श्रुत्वा वाक्यं वाक्यविशारदः यक, यक्तरूपं त्वया देवी बाषितं शुभ दर्शने सदृशं स्त्री स्वभावस्य साद्विनां विनयस्य च स्त्रीत्वं विस्तृत्वा नत्वं समरतासि सागरं व्यतित वर्तितुं मामदिष्टाय विस्तीर्णं शतयोजनमायतं द्वितीयं कारणं यच्च प्रवीशी विनयान् विते रामदन््यस्य नरहमी संसर्गमिति जानकी एतत्ते देवी सदृशं पत्न्यास्तस्य महात्मनः काह्यान्यास्त्वामृते देवी ब्रूयाद्वचनमीदृशम् शोष्यते चैव काकुस्तः सर्वं निरवशेषतः

उत्तरत्वान् महोददे रामस्यादात्मनैः शैव मयैतस्सुमुदी समुदीरितम्

उवाच वचनं प्रियं शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पदे तापसा श्रमवासिन्याः प्राज्यमूलफलोदके तस्मिन् सिद्धाश्रिते देशे मन्दाकिन्य अविद्रतः अविद्रतः अविद्रुरत अविद्रुरतः तस्य पवनं कण्डेषु नाना पुष्पसुगन्धिषु विहृत्य सलिलेलि क्लिन्न मम केशमुपाविश्यः ततो मां समायुक्तो वायसः परियु तुण्डयत् तमहं लोष्टमुद्यम्य वारयामि स्म वायसं धारयन् मां काकस्तत्रैव परिलीयते नचाप्युपारम उपारम मनमाम साथ बक्षाति बक्षार्ति बलि भोजन हम उत्कर्ष उत्कर्षण क्याम च दर्शानाम कृत्यायाम मै पक्षिने सम्स्रमाने च वसने ततो दृष्टा त्वया ह्यहम त्वया विहसिता च हम संलज्जिता तदा पक्षिग्रिद्रेन वाक्केन धारिता त्वामुपागता ततश्रान्ताहमुत्सङ्गम् आसीनस्य क्रुद्यन्तीव कृहृष्टेन त्वयाहं परिसान्त्विता बाष्पूर्णमुखी मन्दं चक्षुषी परिमार्जिति परिमार्जति लक्षिताहं त्वया नाथ वायसेन प्रकोपिता परिश्रामाच्च सुप्ताहे हे रागवांके स्मयं स्पहम स्पहम चिरम पर्यायेन न प्रसुप्तश्च ममांके बर्ताग्रज़ह सतत्र पुनरेवाथः वायसं समुपागत, समुपागतं समुपागमतं ततः सुप्तप्रबुद्धाम् बाम मम रागवांकतं समुत्तितं वायसं सहसागम्यं विरादसं स्थनांतरे पुनः पुनरतोमृशं ततः समुत्थितो रामो मुक्ते शोणितबिन्दुभिः वायसेन ततस्तेन बलवत् बलवत्क्लिशय क्लिश्यमानया समया बोधित श्रीमान् सुखं सुखमु

रुधिरैस्तक्ष्णै मार्मे मार मामेवाभिसुखं स्थितम् पुत्रः किल सर शक्रस्य वायसः पतताम्बरः धरान्तरं गतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहु कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूरां मतिं मतिमताम्बरः सदर्भसंस्तार संस्तराद् गृह्य ब्रह्मणोऽस्त्रेण योजयत् सदीप्तैव जज्ज्वालाभिो द्विजम् सतं प्रदीप्तं चिक्षेप दर्भं तं वायसं प्रति ततस्तु वायसं दर्भः सोम्बरेणु जगामः अनुसृष्टस्तदा काको जगाम विविधां गतिं त्राणकाम लोकं सर्वं वैविचचारः सपित्रा च परित्यक्तः सर्वैष परमर्षिभिः त्रिलोकान् संपरिक्रम्य तमेव शरणं गतः निपतितं भूमो वदार वदार तम निपतितं भूमौ शरण्या शरणागतं वदारहमिति वदारमपिका कुस्तः कृपया पर्यपालय नशर्मलब्धवा लोकेशूतमेव शरणं गतः परिद्यूनं विवर्णं च पतमानं तमब्रवी मोगय मोगमस्त्रं नशक्यं तु ब्राह्मण कर्तुं न अतदुच्छ्यतां हिनस्तु ही, दक्षिण ी ततस्तस्याक्षिकाकस्य हिनस्ति स्म न स दक्षिणं दत्त्वा तु दक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः स नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन प्रतिपेदे स्वमालयं मत्कृते काकमात्रोऽपि ब्रह्मास्त्रं समुदीरितं वस्माद्यो कस्माद्यो मा हरस्वत्तः क्षमसे तं महीपते कुरुष्व महोत्साहं कृपा मयि त्वया नाथवती नाथ अनाथा इव दृश्यते अनुशंस्यं परो धर्मस्त्व एव मया श्रुतम् जानामि त्वमहावीर्यं महावीर्यं महोत्साहं महाबलम् अपारवारमक्षोभ्यं गाम्भीर्यात्सागरोपमं भर्तारं सस ससमुद्राया धरण्यावासवोपमम् एवमस्त्रविदां श्रेष्ठो बलवान् सत्त्ववानपि किमर्थमस्त्रं रक्षस्सु न योजयसि राघव न नागानापि गन्धर्व न सुरा न रामस्य समरे वेगं शक्ता प्रति तस्य तस्य वीर्यवतचित् मयि संभ्रम संब्रमह न शर तीक्षण क्षय नयति राक्ष भ्रातृरा ब्रा, देशम आदा कस्य हि मं वीर परित्राति महाबल यदि तौ पुरुष व्याग्रो पुरुषव्याघ्रौ वाग्विन् वाग्विन्द्रमतेजसौ सुराणामपि दुर्दर्शौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन् महदस्ति न संशयः समर्थावपि तौन् नावेक्षेते परन्तपौ वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितम् अत ब्रवीन् महातेजा हनुमान्

पत्रो कवि रामो देवी सत्येन तेषपे रामे दुक्का बिप्रण दुक्का बिपन्ने लक्ष्मण परितप्यते कतंचि भवती दृष्टा नश काल परिशोचितुम इमं मुहूर्तं दुक्कानां अंतं द्रक्षति द्रक्षसि सोशोभने नाउ भव पुरुष व्याघ्र राजपुत्रो महाबलौ त्वद् दर्शन कृतोत्साहौ लोकान् भस्मी करिष्यतह हत्वा च समर क्रूरं रावणं सह बांदवम राघवस्वां विशालाक्षित्वां पुरीं प्रतिनेष्यति गृहीयद्रगवो वाचो लक्ष्मणस्य महाबलः सुग्रीवो वापि तेजस्वी हरयो वा समागताः इत्युक्तवती तस्मिंश्च सीता पुनरथा ब्रवी उवाच शोकसन्तप्ता हनुमन्तं प्लवङ्गमं कौसल्यालोकभर्तारं तं मम मनस्विनी सुखं च शिरसा चाभिवादय स्र स्रजश्च सर्वरत्नानि प्रियाया ऐश्वर्यं च विशालायां पृथिव्यामपि दुर्लभं पितरं मातरं चैव स सम्मान्याभिप्र प्रसाद्य च अनुप्रव रामं सुमित्रायेन सुप्रजाः आनुकूलेन धर्मात्मा त्वक्त्वा सुखमनुत्तमं अनुगच्छति काकुस्तम ब्रातरं पालयन् वने सिंहस्कंधो महाबाहु मनस्वी प्रियदर्शनः पितृवद् वर्तते रामे मातृवन्मां समाचर कृयां क्रियामानं तदा वीरो नतुर नतुमां वेद लक्ष्मणः वृद्धो तपसी सेवी लक्ष्मी वांशक्तो मन बहुभाषिता राजपुत्र प्रिय श्रेष्ठ सदृश श्वशुर से मत प्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो नियुक्तो नियुक्त

वमस्मिन कार्यनिर्वोह निर्वाहे प्रमाणं हरियूथप राघवस्वत्स्वमारंबान मययत्न परोभवे इदं ब्रूयाशमे नाथं शूरं रामं पुनपुनः जीवितं धारयष्यामी मासं दशरथात्मज ऊद्वममासनजीवेयम् सत्येनाहं प्रवीमिते रावणेनो परुद्धार्मां निकृत्य र्हसि वीरत्वं पापालादिव कौशिकीं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास नह्यस्य प्राभवद्भुजः मणित्न कपिवर प्रतिगृहया सीता प्रदक्षिण्वा प्रणत पार्शत स्थित हर्षेण महता युक्त सीता दर्शन दर्शन जे जेन सह हृदय नौ लक्ष्मण स लक्ष्मण मणिवर मुह्यम जनकनृपात्मजयाधा गिरीवर पवनावूत मुक्त सुखिमन सुखित मनासक्रम प्रपेदे इशे श्रीमद् राये वाल्मीकि आदि सुंदरकांडे अष्टाश